श्रीगणेशाय नमः। ॐ सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहाराजै जायते सततं नृणां। पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। आदित्यसविता सूर्यः पूषार्कः शीघ्रगो रविः भगस्त्वष्टार्यमाहंसो हेलिस्तेजोनिधिर्हरिः। दिननाथो दिनकरस्सप्तसप्तिः प्रभाकरः विभावसुर्वेदकर्ता वेदाङ्गो वेदवाहनः। हरितश्वः कालभद्रः कर्मसाक्षी जगत्पतिः। पद्मिनी बोधको भानुर्भास्करः करुणाकरः। द्वादशात्मा विश्वकर्मा लोहिताङ्गस्तमोऽनुतः। जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः। भूताश्रयो ग्रहपते सर्वलोकनमस्कृतः। जपाकुसुमशङ्काशो भास्वानदितिनन्दनः। ध्वान्ते भसिंह सर्वात्मा लोकनेत्रो विकर्तनः। मार्तण्डो मिहिरः सूर्यस्तपनो लोकतापनः। जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः। सहस्ररश्मिस्तरणैर्भगवान् भक्तवत्सलः। विवस्वानादिदेवेश्च देवदेवो दिवाकरः। धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः। चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः। दुःखशोकापहर्ता च कमलाकर आत्मभुः। नारायणो महादेवो रुद्रः पुरुष ईश्वरः। जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः। इन्द्रो नलो यमश्चैव नैऋतो वरुणो निलः। श्रीद ईशान इन्दुश्च भौमः सौम्य गुरुः कविः। शौरिर्विद्युन्तुतः केतुः कालः कालात्मको विभुः। सर्वदेवमयो देवः कृष्णः कामप्रदायकः। य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरम्। सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः। पुत्रवान् धनवान् श्रीमान् जायते स न संशयः। रविवारे पठेद्यस्तु नामानि एतानि भास्वतः। पीडा शान्तिर्भवेत् तस्य ग्रहाणाय च विशेषतः। सद्यः सुखमवाप्नोति चायुर्दीर्घं च निरुजम्। इति श्रीभविष्यपुराणे आदित्यस्तोत्रं सम्पूर्णम्। ॐ सूर्याय